ओम श्री परमात्मने नमः। अथ त्रयोदशोऽध्यायः। क्षेत्रक्षेत्रज्ञ विभागयोगः। अर्जुन उवाच प्रकृतिं पुरुषं चैव क्षेत्रं क्षेत्रज्ञमेव च एतद् वेदितुमिच्छामि ज्ञानं ज्ञानेन च केशव। श्रीभगवानुवाच इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते एतद्यो वेति तं प्राहुः क्षेत्रज्ञ इति तत्त्वितः। क्षेत्रज्ञश्चाभिमा विद्धि सर्वक्षेत्रेषु भारत। क्षेत्रज्ञयोर्ज्ञानं यत्तज्ज्ञानमतं मम तत्क्षेत्रज्ञश्च यादृश्च यद्विकारि यदश्च यत् स च यो यत्प्रभावश्च तत्समासेन मे शृणु। ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेमदुद्भिर्विनिश्चते महाभूतान्यहङ्कारः बुद्धिरव्यक्तमेव च इन्द्रियाणि दशकञ्च पञ्चेन्द्रियगोचराः इच्छा द्वेषः सुखं दुःखं संघातश्चेतना धृतिः एतत्क्षेत्रं समासेन सविकारमुदाहृतम् अमानित्वमदम्भित्वम् अहिंसा क्षान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यं यमात्मविनिग्रहः। इन्द्रियार्थेषु वैराग्यम् अहङ्कार एव च जन्म मृत्युजरा व्याधि दुःखदोषानुदर्शनम् आसक्तिरैरभिष्वाङ्कः पुत्रधारः गृहादिषु नित्यं च संसचित्तत्वम् इष्टानिष्टोपपत्तिषु मयि चानन्ययोगेन भक्तिरव्यभिचारिणी विविक्तदेशसेवित्वम् अरतिर्जनसंसदि अध्यात्मज्ञाननित्यत्वम् तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानमिति प्रोक्तम् अज्ञानययदोत्यन्यथा ज्ञेयः तत् प्रक्ष्यामि यज्ञात्वामृतमश्नुते अनादिमत्परं ब्रह्म न सत्तन्नासदुच्यते सर्वतः पाणिपादं तत् सर्वदोक्षिषिमुरुमुखम् सर्वतः श्रुतिमल्लोके सर्वामृतै तिष्ठति सर्वेन्द्रियगुणभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभृच्छैव निर्गुणं गुणभोक्तृत च बहिरन्तश्च भूतानाम अचरं चरमेव च सूक्ष्मत्वात् तद्विज्ञेयं दूरस्थं चान्ति ये च तत् अविभक्तं च भूतेषु विभक्तं
तमिव च स्थितं भूतभर्तृ च तज्ज्ञेयं ग्रसिष्णु परभविष्णु च ज्योतिषामपि तज्ज्योतिः तमसः परमुच्यते ज्ञानज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विशिष्टितम् इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्तये विज्ञाय मद्भावो योपपद्यते प्रकृतिं पुरुषं चैव विद्यानीति उभावपि विकारं गुणांश्चैव विद्धि प्रकृतिसम्भवान् कार्यकारणकर्तृत्वे हेतुः प्रकृतिरुच्यते पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते पुरुष प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान् कारणं गुणसङ्गोश्च तदसत्यो निजन्मसु उद्भद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वरः परमात्मेति चाव्युक्तः देहेऽस्मिन् पुरुषः परः य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते ध्यानेन नात्मनि पश्यन्ति केचिदात्मानमात्मना अन्ये सांख्येन योगेन कर्मयोगेन चापरे अन्ये त्वेवमजानन्तः श्रुत्वान्येभ्य उपासते तेऽपि चातितरन्त्येव मृत्युं श्रुतिपरायणाः यावत् संज्ञायते किञ्चित् सत्वं सदावरजङ्गमं क्षेत्रज्ञसंयोगात् तद्विद्धि परदर्शभ समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यत्स्व विनश्यन्तं यः पश्यति स पश्यति समं पश्यन् हि सर्वत्र समवस्थितमीश्वरं न हि नस्त्यात्मनात्मानं ततो याति परां गतिं प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तथात्मानम् अगर्तारं स पश्यति यथा भूत पृथक् भावम् एकस्थमनुपश्यति तथैव च विस्तारं ब्रह्म संवद्यते तदा अनादित्वान् निर्गुणत्वात् परमात्मायमव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते यथा सर्वगतं संक्ष्याद् आकाशन्नोपलिप्यते सर्वत्रावस्थितो देहे तथात्मानोपलिप्यते यथा प्रकाशयत् एकः कृत्स्नल्लोकमिमं रविः क्षेत्रं क्षेत्री तथा कृत्स्नं
प्रकाशयति भारत क्षेत्र क्षेत्रज्ञोरेवम् अन्तरज्ञान चक्षुषा भूत प्रकृति मोक्षञ्च ये विदुर्यान्ति ते परम्। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्याया योगशास्त्रे श्रीकृष्णार्जुन संवादे क्षेत्रज्ञ विभाग योगो नाम त्रयोदशोऽध्यायः। ओम श्री परमात्मने नमः। अथ चतुर्दशोऽध्यायः गुणत्रय विभाग योगः। श्री भगवानुवाच परं भूय प्रवक्ष्यामि ज्ञानानज्ञानमुत्तमम् यज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गताः इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्गेऽपि नोपजायन्ति प्रलये न व्यतन्ति च मम यो निर्मगत् ब्रह्म तस्मिन् गर्भं दधाम्यहम् स्वम्भवद्भूतानो ततो भवति भारत सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति याग तासां ब्रह्ममहद्योनिः अहं बीजप्रदः पिता सत्वं रजस्तम इति गुणाः प्रकृतिः संभवाः निबध्नन्ति महाबाहो देहिनमव्ययम् तत्र सत्त्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ रजो रागात्मकौ विद्धि तृष्णासङ्गसमुद्भवम् तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनम् तमस्त्वदज्ञानौ विद्धि मोहनं सर्वदेहिनां प्रमदालस्य निद्राभिः तन्निबध्नाति भारत सत्वं सुखे संययति रजः कर्मणि भारत ज्ञानमावृत्य तु तमः प्रमदे संजयत्युत रजस्तमश्चाभिभूय सत्वं भवति भारत रजसत्वं तमश्चैव तमः सत्वं रजस्तथा सर्वद्वारेषु देहेऽस्मिन् प्रकाशबुभजायते ज्ञानं यथा तदा विद्यात् विवृद्धं सत्त्वमित्युत लोभः प्रकृतिररम्भः कर्मणामशस्पृहा रजस्येतानि जायन्ते विवृद्धे भरतर्षभ अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते विवृद्धे गुरुनन्दन यदा सत्त्वे प्रवृत्ति
तेथु प्रलययादिदेहभृत् तदोत्तमं विविधा लोकानमला प्रतिपद्यते रजसि प्रलयं गत्वा कर्मसङ्गीषु जायते तथा प्रलीनस्तमसि मूढयोनिषु जायते कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलं रजसस्तु फलं दुःखं ज्ञानं तमसः फलं सत्त्वा संज्ञायते ज्ञानं रजसो लोभ एव च प्रमादमोहौ तमसः भवतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्थाः मध्ये तिष्ठन्ति राजसाः जघन्यगुणवृत्तिस्थाः अधो गच्छन्ति तामसाः नान्यन् गुणेभ्यः कर्तारं यदा दृष्टानुपश्यति गुणेभ्यश्च परं वेति मद्भावं सोऽति गच्छति गुणानेतानदीत्यन्त्री देयी देहसमुद्भवान् जन्म मृत्यु जरा दुःखैः विमुक्तो मृतमश्नुते अर्जुन उवाच कैर्लिङ्गैः स्त्रीन् गुणानेतान् अधीतो भवति प्रभो किमाचारः कथञ्चैतान् त्रीन् गुणानधिवर्तते श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृद्धानि न निवृत्तानि काङ्क्षति उदासीनवदासीनः गुणैर्यो न विचाल्यते गुणा वर्तन्त इत्येव योऽवतिष्ठति नेङ्गते समदुःखसुखस्वस्थः समलोष्टाश्मकाञ्चनः तुल्यप्रिया प्रियो धीरः तुल्यनिन्दात्मसंस्तुतिः मानपमानयोस्तुल्यः तुल्यो मित्रारिपक्षयोः सर्वारम्भपरित्यागी गुणाधीतः स उच्यते माञ्चयो व्यभिचारेण भक्तियोगेन सेवते स गुणान् समद्धीत्यैतान् ब्रह्म भूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्याव्ययस्य च शाश्वतश्च धर्मस्य सुखस्यैकान्तिकस्य च ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे गुणत्रय विभागयोगो नाम चतुर्दशोऽध्यायः। ॐ श्री परमात्मने नमः। अथ पंचदशोऽध्यायः पुरुषोत्तमयोगः। श्री भगवानुवाच
ऊर्ध्वमूलमतः शाकम् अश्वत्थं प्रागुरव्ययम् चन्तांसि यस्य पर्णानि यस्तौ वेद स वेदवित् अश्चोर्ध्वं प्रसृतास्तस्य शाखाः गुणप्रवृद्धा विषयप्रवालाः अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येग तथोपलभ्यते नान्तो न चादिर्न सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत् परिमार्गितव्यं यस्मिन् गदा न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी निर्माणमोहा जितसङ्गदोषाः अध्यात्मनित्या विनिवृत्तकामा द्वन्द्वैर्विमुक्ता सुखदुःखसंज्ञैः गच्छन्त्यमूढाः पदमव्ययं तत् न भासयते सूर्यः न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरै यदवाप्नोति यच्चाव्युत्क्रामदीश्वरः गृहीद्वैतानि संयाति वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितौ वापि भुञ्जानौ वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यदन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यदन्तोपकृतात्मनैनं पश्यन्त्यचेतसः यदादित्यगदं तेजः जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम् कामाविश्य च भूतानि धारयाम्यगमोजसा पुष्णामि चौषधिः सर्वाः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणपानसमायुक्तः पचाम्यन्न चतुर्विधम् सर्वैस्य चाहं हृदि सन्निविष्टः मत्तः स्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैर्वरमयमेव वेद्यः वेदान्तकृत्वेदविदेह चाहम् द्वाविनौमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि
कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाकृतः यो लोकत्रयमाविश्य बिभर्त्यव्यय ईश्वरः यस्माक्षरमधीतोऽहम् अक्षरादभिचोत्तमः अतोऽस्मि लोको वेदे च प्रतितः पुरुषोत्तमः यो मामेवमसम्मूढः ज्ञानादिपुरुषोत्तमं स सर्वविद् मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद् बुद्ध्वा बुद्धिमान् स्यात् कृतकृतश्च भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः। ॐ श्री परमात्मने नमः। अथ षोडशोऽध्यायः दैवासुरसम्पद्विभाग योगः। श्रीभगवानुवाच अभयं सत्त्वसंशुद्धिः ज्ञानयोगव्यवस्थितिः ध्यानन्तमश्च यज्ञश्च स्वाध्यायस्तव आर्जवम् अहिंसा सत्यमक्रोधः त्यागशान्तिपैशुनम् दया भूतेष्वलोलुप्तम् माध्वं हरिरचपाचापलं तेजक्षमा धृतिश्चौषं द्रोहो नातिमानिता भवन्ति सम्पदं दैवी अभिजातस्य भारत दम्भो दर्भोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थ सम्पदमासुरी दैवी सम्पत् विमोक्षाय निबन्धायासुरी मता माक्षुषः सम्पदं दैवी अभिजोदोषि पाण्डव द्वौ भूतसर्गौ लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरशः प्रोक्तः आसुरं पार्थ मे शृणु प्रवृत्तिं च निवृत्तिं च जनान विदुरासुराः नौ शौचन्नापि चाचारः न सत्यन्तेषु विद्यते असत्यमप्रतिष्ठन्ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहैतुकम् एतान् दृष्टिमवष्टभ्य नष्टात्मानोऽल्पयुद्बुद्धयः प्रभवन्त्यग्रकर्माणः क्षयाय जगतो हिताः काममाश्रित्य दुष्पूरम् दम्भमानमदान्विताः मोहात् गृहीत्वा सद्ग्राहान् प्रवर्तन्ते शुचिव्रताः
व्रताः चिन्तामपरिमेषाञ्च प्रलयान्तामुपाश्रिताः कामोपभोगपरमा ये धावदिति निश्चिताः आशापाशतैर्भक्ताः कामक्रोधपरायणाः ईहन्ते कामभोगर्थम् अन्योन्येनार्थसञ्चयान् इदमद्य मया लब्धम् इमं प्राप्स्ये मनोरथम् इदमस्तीधिमभिने भविष्यति पुनर्धनम् असौ मया हतशत्रुः हनिष्ये चापरानपि ईश्वरोऽहमहं भूहि सिद्धोऽहं बलवान् सुखी आढ्योऽभिजनवानस्मि योगन्योऽसि सदृशो मया यक्षे दास्यामि मोदिष्ये इत्यज्ञानविमोहिताः अनेकचित्तविभ्रान्तः मोहजालसमावृताः प्रसक्ता कामभोगेषु भदन्ति नरकेषु च आत्मसम्भाविधा सब्धाः धनमानमदान्विताः यजन्ते नाम यज्ञस्ते दम्भेनाविधिपूर्वकम् अहङ्कारं बलं दर्पं कामं क्रोधं च संश्रिताः मामात्मपरदेहेषु प्रद्विषेन्दोऽभ्यसूकयकाः तानहं द्विषधकृणान् संसारेषु नराधमान् क्षिपां यजस्रमसुषुभान् आशुरीष्वेव योनिषु आसुरीयोनिमा भन्नाः मूढा जन्मनि जन्मनि मा प्राप्यैव कौन्तेय ततो यान्त्यधमां गतिम् त्रिविधं नरकस्येदं द्वारनाशनमात्मनः कामः क्रोधस्तथा लोभः तस्मात् तत्रयं त्यजेत् एतद्विमुक्तः कौन्तेय तमोद्वारस्त्रिभिर्नरः आचरत्यात्मनः श्रेयः ततो याति परां गतिं यः शास्त्रविधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखं न परां गतिं तस्मात् शास्त्रं प्रमाणन्ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्राविधानोक्तं कर्म कर्तुमिहासि ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे दैवासुरसम्पद्विभोगयोग नाम षोडशोऽध्यायः। ओम श्री परमात्मने नमः। अथ सप्तदशोऽध्यायः श्रद्धात्रय विभाग योगः। अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य
सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठातु का कृष्ण सत्तमो रजस्तमः श्रीभगवानुवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु सत्त्वानुरूप सर्वस्य श्रद्धा भवति भारत श्रद्धामयोऽयं पुरुषः यो यच्छ्रद्धस्य स एव सः यजन्ते सात्विका देवा यक्षरक्षांसि राजसाः प्रेतान् भूतगणां चान्ये यजन्ते तामसा जनाः अशास्त्रविदं घोरं तप्यन्ते तपो जनाः दम्भा अहङ्कारसंयुक्ताः कामरागफलान्विताः कर्ष्यन्तः शरीरस्थं भूतग्रामचेतसः माञ्चैवान्तः शरीरस्थं तान् विद्यासुरनिश्चयान् आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तथा दानं तेषां वेदमिमं शृणु आयुः सत्त्वबलारोग्य सुखप्रीतिविवर्धन रस्या स्निग्धा स्थिरा हृद्या आहारः सात्विकप्रियाः कड्वं लवणाद्युष्णदीक्ष्णरूक्षविदाहिनः आहारराजसश्रेष्ठाः दुःखशोकामयप्रदाः यातयामङ्गधरसं भूतिपर्युषदं च यत् उच्छिष्टमभिचामेध्यं भोजनं तामसः प्रियम् अपलाकाङ्क्षिभिर्यज्ञः विधितृष्टो यज्यते यष्टव्यमेवति मनः समाधाय स सात्विकः अभिसन्धाय दुर्फलं दम्भार्थमभिचैव यत् युज्यते भरतश्रेष्ठ तयज्ञो विद्धि राजसं विद्धिहीनमसृष्टान्नं मन्त्रहीनमदक्षिणं श्रद्धा विरहितयज्ञं तामसं परिचक्षते देवद्विजगरूपाङ्गं भोजनं शौचमार्जवं ब्रह्मचर्यमहिंसा च शारीरं तपमुच्यते अनुद्वेगकरौ वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायाभ्यसनं चैव वाङ्मयं तपमुच्यते मनः प्रसादः सौम्यत्वं मौनमात्मविनिग्रहः भावसंशुद्धिरेत्यत् तपो मानसमुच्यते श्रद्धया परया तप्तं तप्तस्त्रिविधं नरैः अपलाकाङ्क्षिभिर्युक्तैः सात्विकं परिचक्षते सत्कारमानभूजार्थं तपोतं वेन चैव यत् क्रियते तदिह प्रोक्तं राजसञ्चवमध्रुवं मूढग्राहेण तत्मनो यत् पीडया क्रियते तपः
परस्योत्सादनार्थं वा तत्तामसमुदाहृतं ताददातव्यमिति यद्दानं दीयतेनुपकारिणे देशकाले च पात्रे च तद्दानं सात्विकं स्मृतं यत् प्रत्युपगार्थं फलमुक्तिस्य वा पुनः दीयते च प्रलिप्तं तद्दानं राजसं स्मृतम् आदेशकाले यद्दानम् अपात्रेभ्यश्च दीयते असत्कृतमवज्ञातं तत्तामसमुदाहृतम् ॐ तत्सदिति निर्देशक ब्राह्मणस्त्रिविधः सुस्मृतः ब्राह्मणस्तेन वेदाश यज्ञाश विहिताः पुरा तस्मादोमित्युदाहृत्य यज्ञदानतपः क्रियाः प्रवर्तन्ते विधानोक्ताः सततं ब्रह्मवादिनां तदित्यनभिछन्दाय फलयज्ञतपः क्रियाः दानकरीयाश विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सदित्येतत् प्रयुज्यते परश्चते कर्मणि तथा सच्छब्दः पार्थ युज्यते यज्ञे तपसि दाने च स्थितिः चोच्यते कर्म चैव तदर्थीयं स्थित्येवाभिधीयते अश्रद्धया कृतं तत्त्वं तपस्तप्तं कृतं च यत् असदित्युच्यते पात न च प्रेत्य नो ह्यः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रद्धात्रयविभागयोगो नाम सप्तदशोऽध्यायः। ॐ श्री परमात्मने नमः। अथ अष्टादशोऽध्यायः मोक्षसंन्यासयोगः। अर्जुन उवाच संन्यासस्य महाभागो तत्त्वमिच्छामि वेदितुं त्यागश्च हृषिकेशस्मृत पृथक्केशिनिषूदन श्रीभगवानुवाच काम्यानां कर्मणां न्यासं संन्यासं कवयो विदुः सर्वकर्मफलत्यागं प्राहुस्त्यागौ विचक्षणाः त्याजन् दोषवदित्येके कर्म प्राहुर्मनीषिणः यज्ञदानतपः कर्म न त्याज्यमिति चापरे निश्चयं शृणु मे तत्र त्यागे भरतसत्तम त्यागो विपुरुषो व्याघ्र त्रिविधः सम्प्रकीर्तितः यज्ञदानतपः कर्म न त्याज्यं कार्यमेव तत् यज्ञो दानं तपश्चैव भावनानि मनीषिणा एतान्यपि तु कर्माणि सङ्गं त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थ निश्चितं मदमुच्यते
नियतस्य तु संन्यासः कर्मणो नोपपद्यते मोहात् तस्य परित्यागः तामसः परिकीर्तितः दुःखमित्येव यत्कर्म कायक्लेशभयात् त्यजेत् सकृत्वा राजसं त्यागं नैव त्यागफलं लभेत् कार्यमित्येव यत्कर्म नियतं क्रियते अर्जुन संगं त्यक्त्वा फलं चैव सत्यागः सात्विको मतः न त्वेष्ट्य कुशलं कर्म कुशलेनानुषज्यते त्यागी सत्त्वसमाविष्टः मेधावी छिन्न संशयः न हि देहभृता शक्यं त्यक्तुं कर्माण्यविशेषतः यस्तु कर्मफलत्यागी सत्यागीत्यभिधीयते अनिष्टमिष्टं मिश्राञ्च त्रिविधं कर्मणः फलं भवत्यत्यागिनां प्रेत्य न तु सन्न्यासिनां क्वचित् पञ्चैतानि महाबाहो कारणानि निबोध मे सांख्येय कृतां ते प्रोक्तानि सिद्धये सर्वकर्मणाम् अधिष्ठानं तथा कर्ता करणं च पृथक्विदं विविधाश्च पृथक् चेष्टाः दैवं चैवात्र पञ्चमं शरीरमाङ्मनोभिर्यत् कर्म प्रारभते नरः न्यायौ वा विपरीतौ वा पञ्चैते तस्य हेतवः तत्रैवं सति कर्तारम् आत्मानं केवलं तु यः पश्यत्यकृतबुद्धित्वात् न स पश्यति धूर्मति यस्य नाहङ्कृतो भावः बुद्धिर्यस्य न लिप्यते हत्वापि स इमान् लोकान् न हन्ति न निबध्यते ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना करणं कर्म कर्तेति त्रिविधः कर्म संग्रहः ज्ञानं कर्म च कर्ता च त्रिधैव गुणभेदतः प्रोच्यते गुणसंख्याने यथावत् शृणुतान्यपि सर्वभूतेषु येनैकं भावमव्यभयमीक्षते अविभक्तौ भक्तेषु तज्ज्ञान विद्धि सात्विकं पृथक्त्वेन तु यज्ञानं नानाभावान् पृथक् विधान वेत्ति सर्वेषु भूतेषु तज्ज्ञानो विद्धि राजसं यत् कृत्स्नवते कस्मिन् कार्ये सक्तमहैतुकम् आदत्वाद्धवदल्पं च तत्तामसमुदाकृतं नियतं सङ्गरहितम् अरागद्वेषतः कृतम् आपलप्रेप्सुना कर्म यत्तत् सात्विकमुच्यते यत्
तु कामेप्सुना कर्म साहंकारेण वा पुनः क्रियते बहुलायासं तद्राजसमुदाहृतम् अनुबन्धं क्षयं हिमसाम् अनपेक्ष्य च पौरुषं मोहाधारप्यते कर्म यत्तत्तामसमुच्यते मुत्सङ्गो नौवादि त्रित्युत् सागसन्मन्वितः सिद्धय सिद्धयोर्निर्विकारः कर्ता सात्विक उच्यते रागी कर्म फल प्रेप्सुः लुब्धो हिंसात्मको शुचिः हर्षशोकान्वितः कर्ता राजसः परिकीर्तितः आयुक्तः प्राकृतः शब्दः षटो नैष्कृतिकोलसः विषादी दीर्घसूत्रस्य कर्ता तामस उच्यते बुद्धे भेदं धृतेश्चैव गुणतस्त्रिविधं शृणु प्रोच्यमानमशेषेण पृथक् तेन धनञ्जय प्रवृत्तिं च निवृत्तिं च कार्याकार्ये भये बन्धं मोक्षं च या वेत्ति बुद्धिः सा पार्थ सात्विकी यया धर्ममधर्मं च कार्यं चागकार्यमेव च अयथावत् प्रजानाति बुद्धिः सा पार्थ राजसी अधर्मं धर्ममतीया मन्यते समसा वृथा सर्वार्थान् विपरीतांश बुद्धिः सा पार्थ तामसी धृत्या यया धारयते मनः प्राणेन्द्रियः क्रियाः योगेन व्यभिचारिण्या धृतिः सा पार्थ सात्विकी यया तु धर्मकामार्था धृत्या धारयतेऽर्जुन प्रसंगेन फलाकांक्षी धृतिः सा पार्थ राजसी यया स्वप्नभयं शोकं विषादं मदमेव च न विमुञ्चति दुर्मेधात् धृतिः सा पार्थ तामसी सुखं द्विविधानीन्द्रिविधं शृणु मे भरतर्षभ अभ्यसाद्रमते यत्र दुःखान्तश्च निगच्छति यत्तथग्रे विषमिव परिणामे मृदोपमं तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धिप्रसादजं विषयेन्द्रियै योगान् यत्तथग्रे मरुधोपमं परिणामे विषममिव तत्सुखं राजसं स्मृतं यत्क्रेचानुबन्धे च सुखं मोगनमात्मनः निद्रालस्य प्रमादोत्थं तत्तामसमुदाहृतं न तदस्ति पृथिव्या वा दिवि देवेषु वा पुनः सत्वं प्रकृतिजैर्मुक्तं यदेभिः स्यात् त्रिभिर्गुणैः ब्रह्मण क्षत्रियविशां शूद्राणां च परन्तप कर्माणि प्रविभक्तानि स्वभावप्रभवैर्गुणैः शमोदमस्तभश्चौषं शान्तिरार्जवमेव च ज्ञानं विज्ञानमास्तिक्यं ब्रह्म कर्म स्वभावजम्
शौर्यं तेजो धृतिर्दाक्ष्यं युद्धे चाप्यफलानयपलायनं दानमीश्वरभावस्य शास्त्रं कर्म स्वभावजं कृषिगौरक्ष्य वाणिज्यं वैश्यकर्म स्वभावजं परिचर्यात्मकः कर्म शूद्रस्याभिस्वभावजं स्वे स्वे कर्मण्यभिरतः संसिद्धिर्लभते नरग स्वकर्मनिरतः सिद्धिं यथा विन्दति तच्छृणु यतः प्रवृत्तिर्भूताना येन सर्वमिदं ततं सर्वकर्मणा तमः पर्श्य सिद्धिर्विन्दति मानवः श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वभावनियतं कर्म कुर्वं नाप्नोति किल्बिषं सहजं कर्म कौन्तेय सदोषमभिनत्यजेत् सर्वारम्भा हि दोषेण धूमेनाग्निर्वावृताः असक्तबुद्धिः सर्वत्र जितात्मा विगतस्पृहः नैष्कर्म्यसिद्धिं परमां सन्न्यासेनाधिगच्छति सिद्धिं प्राप्तो यथा ब्रह्म तथाप्नोति निबोध मे समासेनैव कौन्तेय निष्ठा ज्ञानस्य या परा बुद्धया विशुद्धया युक्तः धृत्यात्मानन्नियम्य च शब्दादीन् विषयान् त्यक्त्वा रागद्वेषो युद्धस्य च विविक्तसेवी लघ्वाशी यदवाग्धाय मानसग ध्यानयोगपरो नित्यं वैराग्यं समुपाश्रितः अहंकारं फलबलं दर्पं कामं क्रोधं परिग्रहं विमुच्य निर्ममः शान्तः ब्रह्मभूयाय कल्पते ब्रह्मभूतः प्रसन्नात्मा न शोचति न काङ्क्षति समः सर्वेषु भूतेषु भक्तिर्लभते परा भक्त्या मामभिजानाति यावान्यश्चामि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशते तदनन्तरं सर्वकर्माण्यपि सदा कुर्वाणो मद्व्यभाषयः प्रसादतवाप्नोति शाश्वतं पदमव्ययं चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धियोगमुपाश्रित्य मच्चित्तः सततं भव मच्चित्तः सर्वदुर्गाणि मत्प्रसादात् प्रियस्यसि अथ चेत्त्वम् अहङ्कारन् न शोष्यसि विनङ्क्ष्यसि यदहङ्कारमाश्रित्य न योत्स्य इति मन्यसे मिथ्यैष व्यवसायस्ते प्रकृतिस्त्वानियोक्ष्यति स्वभावजनेन कौन्तेय निबद्धस्वेन कर्मणा कर्तुं नेच्छसि यत्माहात् करिष्यस्य वशोऽभितत् ईश्वरः सर्वभूतानां हृद्देशेऽर्जुन तिष्ठति भ्रामयन् सर्वभूतानि यन्त्रारूढानि मायया
तमेवं शरणं गच्छ सर्भावेन भारत तत्प्रसादात् परां शान्तिं स्थानं प्राप्यसि शाश्वतम् इति ते ज्ञानमाज्ञातं गुह्यात् गुह्यतरं मया विमृशैतदशेषेण यदेच्छसि तथा क्रूरु सर्वगुह्यतमभूयः शृणु मे परमं वचः इष्टोऽसि मे दृढमिति ततो वक्ष्यामि ते हितं मन्मना भव मद्भक्तः मध्याजी मां नमस्कुरु मामे वैशसि सत्यन्ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वां सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः इत्थं तेनादपस्काय न भक्ताय कदाचन न चाशुश्रुवे वाच्यं न च मां योऽभ्यसूयति नैकं परमं गुह्यं मद्भक्तेष्वभिधास्यति भक्तिं मयि परां कृत्वा मामे वैश्यत्य संशयः न च तस्मान् मनुष्येषु कश्चिन्मे प्रियकृत्तमः भविता न च मये तस्माद् अन्ययः प्रियधरो भुवि अध्यक्ष्यते च इमं धर्म्यं संवादमावयोः ज्ञानयज्ञेन तेनाग इष्टस्याद्मिति मे मतिः श्रद्धावान् समाननसूयश्च शृणुयादभियो नरग सोऽभिमुक्तः शुभान् लोकान् प्राप्नुयात् पुण्यकर्मणां कच्चिदेतच्छ्रुतं पार्थ द्वयैकाग्रेण चेतसा कच्चित् ज्ञानसम्मोहः प्रनष्टस्ते धनञ्जय अर्जुन उवाच नष्टो मोहस्मृतिर्लब्धा धत्प्रसादान्मयाच्युत स्थितितोऽस्मि गतसन्देहः करिष्ये वचनं तव सञ्जय उवाच इत्यहौ वासुदेवश्च पार्थश्च महात्मनः संवादमिममश्रौषम् अद्भुतं रोमहर्षणं व्यासप्रसादात् श्रुतवान् एतत् गुह्यमहं परं योगैयोगेश्वरात् कृष्णात् साक्षात् कथय स्वयं राजन् संसृज्य संवादमिमद्भुतं केशवार्जुनयो पुण्यं हृष्यामि च मुर्मुहुः तच्च संसृज्य रूपमध्यद्भुतं हरेः विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः यत्र योगेश्वर कृष्णः यत्र पार्थो धनुधरः तत्र श्रीर्विजयोर्भूति ध्रुवानीतिर्ममः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्याया योगशास्त्रे श्रीकृष्णार्जुन संवादे मोक्ष संन्यास योगो नाम
अष्टादशोऽध्यायः। कृष्णार्पणम्।